स्मर्यमाणम् अनुमानं स्यादिति सिद्धान्तसूत्रमेव। इतश्च परमेश्वर एव वैश्वानरः तस्य यस्मात् परमेश्वरस्यैव अग्निरास्यं द्यौर्मूर्धा इति ईदृशं त्रैलोक्यात्मकं रूपं स्मर्यते स्मृतिषु उच्यते। अत्र यत् यादृशं द्विमूर्धत्वादिविशिष्टं रूपं यद् उक्तं तत् परमेश्वरस्यैव स्वरूपवर्णनमिति अन्यत्र बहुत्र प्रसिद्धम् इति वदति। यस्य अग्निरास्यं द्यौर्मूर्धा खं नाभिश्चरणौ क्षितिः सूर्यश्चक्षुर्दिशश्रोत्रं तस्मै लोकात्मने नमः इति विश्वरूपवर्णनकाले एतादृशानि वाक्यानि पुराणादिषु वर्तन्ते। एतत् स्मर्यमाणं रूपं मूलभूतां श्रुतिम् अनुमापयत् अस्य वैश्वानरशब्दस्य परमेश्वरत्वे अनुमानं लिङ्गं गमकं स्यादित्यर्थः इति सूत्रार्थः। स्मर्यमाणम् अनुमानं स्यादिति इति सूत्रम्। स्मृतिषु स्मर्यमाणम् इदं स्वरूपं प्रकृतश्रुतिवाक्ये वैश्वानरशब्देन परमेश्वर एव ग्राह्यः इत्यत्र लिङ्गं भवति इत्यर्थः। इति शब्दो हेत्वर्थः। तत् भवतु तत् वा एतद्वा अत्र एतदिति दृश्यते तदित्येव अस्तु। इति शब्दो हेत्वर्थः। स्मर्यमाणम् अनुमानं स्यादिति इति हेतोः। यस्मादिदं गमकं तस्मात् अपि परमेश्वरः तस्मादपि वैश्वानरः परमात्मैव इत्यर्थः। यद्यपि स्तुतिरियं स्तुति खलु इयम् एतदादाय निर्णयो भवति वा इति पृच्छति चेत् यद्यपि स्तुतिरियं तस्मै लोकात्मने नमः इति पर्यवसानमस्ति। अत्र तस्मै लोकात्मने नमः इति स्तुतिरूपं। तथापि स्तुतित्वमपि न असति मूलभूते वेदवाक्ये सम्यक् ईदृशेन रूपेण सम्भवति। इत्युक्ते एतादृशं किञ्चित् रूपं वेदेन उक्तं तस्य मूलं वर्तते तदादाय खलु स्मृतिकाराः स्तुतिं लिखन्ति। अतः अवश्यम् एवं स्वरूपं श्रुतौ अपि वर्णितम् इति ऊहितुं शक्यते इति अर्थः। अस्ति यादृशं रूपं पुराणादौ इदानीं वर्ण्यते तद् वेदेन उक्तमित्येव। अत एव तादृशरूपम् आदाय इदानीम् आराधनादिकं क्रियते। सा शाखा इदानीं नोपलभ्येत इत्येव। यादृशं रूपं वर्ण्यते प्रायेण इदानीं पुराणादिषु वर्ण्यमानं नास्ति खलु। यत्किञ्चित् न चिन्त्यते। स्तुत्यर्थं किमर्थं तथैव वर्ण्यते इति भवति किल। तर्हि यत्किमपि घटत्वेन परमेश्वरः उपास्यते इति न स्यात् खलु। तदेव। अतः तादृशं रूपम् ईदृशं रूपम् एतदर्थम् उपास्यम् इति व्यवस्था वर्तते। लोकेपि पुराणादिषु प्रसिद्धं रूपमादाय इदानीम् आराधनादिकम् इदानीं प्रचलति इति वक्तव्यं। तर्हि तत् पुराणे प्रसिद्धं नाम पूर्वं नासीत् इति न मन्तव्यं। कास्यांश्चित् वेदशाखायां लुप्तायां तादृशं रूपं तथा वर्णितं भवति। केवलं स्मृतिकारः एवं कल्पयति इति न इति। कवीनां कल्पनवत् कल्पनम् इति न मन्तव्यमिति तथा न इति अदृष्टार्थत्वं न स्यात् तदानीम्। अतः तादृशं किञ्चित् वाक्यं वेदे ऊहनीयम् इति। द्यां मूर्धानं यस्य विप्रा वदन्ति खं वै नाभिं चन्द्रसूर्यौ च नेत्रे दिशश्रोत्रे विद्धि पादौ क्षितिञ्च सोचिन्त्यात्मा सर्वभूतप्रणेता इति अन्यद्वाक्यम् अन्यत्र पुराणवाक्यम् इत्येवं जातीयका स्मृतिः उदाहर्तव्या। एवं विधानि समानार्थकानि वाक्यानि अत्र सूत्रे उदाहर्तव्यानि जातम्। इतः परं पुनः पूर्वपक्षं विधाय सिद्धान्तः क्रियते। शब्दादिभ्योऽन्तः प्रतिष्ठानाच्च न इति चेन्न तथा दृष्ट्युपदेशात् असंभवात् पुरुषमपि चैनमधीयते इति एकस्मिन्नेव सूत्रे पूर्वं पूर्वपक्षभागः पश्चात् सिद्धान्तभागः। अत्र कः पूर्वपक्षी आह न परमेश्वरो वैश्वानरो भवितुमर्हति। कुतः? शब्दादिभ्यः अन्तःप्रतिष्ठानाच्च। हेतुद्वयं। शब्दादिभ्यः अन्तःप्रतिष्ठानाच्च
उच्यते अस्य अर्थः वर्ण्यते शब्दस्तावत् वैश्वानरशब्दः शब्द इत्यनेन वैश्वानरशब्दः ग्राह्यः वैश्वानरशब्दबलादेव अयं परमेश्वरो न इति मन्तव्यम् इति वैश्वानरशब्दः न परमेश्वरे सम्भवति अर्थान्तरे रूढत्वात् परमेश्वरे कापि रूढिर्नास्ति परन्तु अग्नौ रूढिरस्ति इति वदति अर्थान्तरे रूढत्वात् जाठराग्नौ तथा अग्निशब्दः स एषो अग्निर्वैश्वानरः इति च अस्ति अन्यत्र यद्यपि इदम् अत्र प्रकरणे इदं वाक्यं नास्ति परन्तु अन्यत्र अस्ति स एषो अग्निर्वैश्वानरः इति बृहदारण्यके अस्ति बृहदारण्यके इत्युक्ते शतपथब्राह्मणे इति लिखन्ति साक्षात् बृहदारण्यकेपि नास्ति अन्यत्र अस्ति अस्तु शतपथब्राह्मणं सी विभागः बृहदारण्यकम् आदिशब्दात् हृदयं गार्हपत्यः इत्याद्यग्नित्रयताकल्पनं शब्दादिभ्यः इत्यस्ति किल आदिशब्देन हेत्वन्तरं स्वीक्रियते किं हेत्वन्तरम् इत्युक्ते अग्नित्रयताप्रकल्पनं त्रिधा त्रयता त्रित्वम् अग्नित्रित्वं हृदयं गार्हपत्यः मनः अन्वाहार्यपचनः आस्यमाहवनीयः इत्येवं त्रयताग्निपरिकल्पनं क्रियमाणमस्ति अग्नित्रयतापरिकल्पनं त्रयताग्निपरिकल्पनम् इति अस्ति अस्ति द्वेधापि अस्ति द्वेधा द्विधा तद्यद्भक्तं प्रथमम् आगच्छेत् तद्धोमीयम् इत्यादिना च प्राणाहुत्यधिकरणता संकीर्तनम् उक्तं किल ह्यः प्राणाग्निहोत्रकाले तत्सम्बन्धी इदम् उपासनं भवति तत्र यद्भक्तम् अन्नं प्रथमम् आगच्छेत् तद्धोमीयं कुत्र जाठराग्नौ तर्हि सर्वमेतद् अग्नेः लिङ्गं जाठराग्नेः विशिष्य सूचकं भवति एभ्यो हेतुभ्यः जाठरो वैश्वानरः प्रत्येतव्यः एकं जातम् एवञ्च शब्दादिभ्यः एवञ्च अंशत्रयं शब्दादिभ्यः इत्यनेन वैश्वानरशब्दः अनन्तरम् अग्नित्रयतापरिकल्पनम् अनन्तरम् एषः अग्निः वैश्वानरः इति श्रुतिः अनन्तरम् अत्रैव जाठराग्न्यधिकरणकत्वेन होमस्य सङ्कीर्तनम् अस्मिन्नेव प्रकरणे एतत् सर्वं दृष्ट्वा अत्र जाठराग्निः वैश्वानरः इति स्वीकर्तव्यं पूर्वपक्षः पुनः हेतुः अन्तःप्रतिष्ठानमपि श्रूयते शब्दादिभ्यः अन्तःप्रतिष्ठानाच्च अन्तःप्रतिष्ठानमपि श्रूयते पुरुषे अन्तःप्रतिष्ठितं वेद इति तच्च जाठरे सम्भवति सम्यक् सम्भवति पुरुषस्य अन्तः जाठराग्निः प्रतिष्ठितः शरीरस्य अन्तः इति यदप्युक्तं मूर्धैव सुतेजाः इत्यादेः विशेषात् एवं विशेषः अस्ति किल मूर्धैव सुतेजाः अग्निर्विश्वरूपः नाम मूर्धैव सुतेजाः इत्यादिना वर्णनं कृतं चक्षुर्विश्वरूपः प्राणः पृथग्वर्त्मात्मा सन्देहो बहुलो इत्यादि रूपम् इदानीं वर्णितं तत् परमेश्वरे एव सङ्गच्छते इति इदानीम् उक्तं तस्य का गतिः इति चेत् पूर्वपक्षी वदति अत्र ब्रूमः कुतो ह्येष निर्णयः यदुभयथापि विशेषप्रतिभाने सति परमेश्वरविषये एव विशेषः आश्रयणीयः न जाठराग्निविषयः इति पूर्वपक्षी पृच्छति सत्यं भवदुक्तरीत्या मूर्धैव सुतेजाः इत्यादि वर्णनं परमेश्वरस्य वर्णनम् इति स्मृतिषु तत्र तत्र प्रसिद्धं तस्मात् परमेश्वरो ग्राह्यः इति भवता निर्णयः क्रियते भोः कथं निर्णयः एवं कर्तुं झटिति कथं निर्णयः कर्तुं शक्यते परमेश्वरपरः कश्चन विशेषः उपलब्धः जाठराग्निपराः अपि अनेके विशेषाः इदानीम् अस्माभिः प्रदर्शिताः तर्हि परमेश्वरपरोपि विशेषः अत्र अस्ति परमेश्वरस्यापि कश्चित् अंशः अत्र श्रूयते जाठराग्नेरपि विशेषाः अत्र कीर्त्यन्ते तर्हि किं ग्राह्यमिति झटिति परमेश्वरः अत्र प्रत्येतव्यः इति कथं भवता निर्णयितुं शक्यते इति पूर्वपक्षी वदति अत्र ब्रूमः कुतो ह्येष निर्णयः यत् उभयथापि विशेषप्रतिभाने सति उभयथापि विशेषाः प्रतीयन्ते परमेश्वरपरापि केचन विशेषाः जाठराग्निपरापि अन्ये विशेषाः तर्हि परमेश्वरविषये एव विशेषः आश्रयणीयः न जाठराग्निविषयः इति कथं
किं विनिगमकं किमपि विनिगमकं नास्ति। तर्हि किं जाठराग्निपरः विशेषः प्रसिद्धः सः ग्राह्यः इति। अथवा इत्युक्ते विनिगमनाविरहेण पर्यवसानमिति न, तर्हि किं कर्तव्यम् इति वदति पूर्वपक्षी। अथवा भूताग्नेः अन्तर्बहिश्च अवतिष्ठमानस्यैव निर्देशो भविष्यति। अथवा एवं क्रियतां, जाठराग्निः इति परित्यज्य भूताग्निः इति स्वीक्रियताम्। भूताग्नेः अन्तः बहिश्च अवतिष्ठमानस्य, अन्तः बहिः सर्वत्र व्याप्तः भूताग्निः। तर्हि अन्तः प्रतिष्ठितत्वम्, अन्तः अपि सः प्रतिष्ठितः, बहिरपि अस्ति इति कृत्वा भूताग्निः स्वीक्रियताम्। तस्यापि हि द्विलोकादिसम्बन्धः मन्त्रवर्णात् गम्यते। द्विलोकादिसम्बन्धो वर्तते। ओहो, परमेश्वरस्यापि सर्वत्र आध्यासिकतादात्म्येन सम्बन्धो वर्तते इति कृत्वा खलु द्विमूर्धत्वादिकं स्थापनीयं। तत्र परमेश्वरस्य द्विमूर्धत्वम् इति किमपि नास्ति। द्विलोकसम्बन्धो वर्तते, मूर्धसम्बन्धोपि वर्तते। अनेके मूर्धानः लोके ये मूर्धानः भवन्ति ते परमेश्वरेण सम्बद्धाः भवन्ति। द्विलोकेनापि सम्बन्धो वर्तते। तत्र मूर्धानमादाय द्विलोकत्वविशिष्टत्वं कल्पयित्वा वक्तव्यं। तर्हि परमेश्वरेपि एवमेव वक्तव्यं, न तु व्यावहारिकं किमपि द्विमूर्धत्वमस्ति तस्य। व्यावहारिकं मायामयं द्विमूर्धत्वमिति न वक्तव्यं, किञ्चित् वैलक्षण्यमस्ति। प्रातिभासिकमेव इदं वक्तव्यम्। एवं खलु, मायामयं चेत् तत्र हिरण्यश्मश्रुः हिरण्यकेशः इति हिरण्यश्मश्रुत्वादिकं लोके कस्यापि न प्रसिद्धम् इति कृत्वा परमेश्वरस्यैव इदं विशिष्य मायामयं रूपम् इति वक्तुं शक्यते। द्विमूर्धत्वमिति किञ्चित् मायामयं रूपमिति अतिरिक्तं रूपम् इति न कल्प्यते। तत् प्रातिभासिकम् इत्येव। व्यावहारिकम् एकं परमेश्वरस्य विशिष्य परमेश्वरेण मायामयं सृष्टं रूपम् इति न कल्प्यते, तदवगन्तव्यम्। लोके एव यदस्ति तद् उपाधित्वेन प्रकल्प्य प्रातिभासिकं स्वरूपं कल्प्यताम्। व्यावहारिकं तु न कल्प्यते, अवश्यं न कल्प्यते इति स्थिते तत्सम्बन्धमात्रेण परमेश्वरे कल्पनीयं द्विमूर्धत्वादिकम्। एवञ्च तत्सम्बन्धमात्रेण परमेश्वरे उपासनार्थं परिकल्प्य परमेश्वरः अत्र वर्ण्यते, पुराणेष्वपि वर्ण्यते इति मन्तव्यं। तर्हि भूताग्निरेव अस्तु, सोऽपि द्विलोकेन सम्बद्धो नास्ति वा, सम्बद्धो वर्तते, तस्य कल्पिताम् इति पूर्वपक्षिणाम् आशयः। एवम् अवगन्तव्यम्। अतः जाठराग्निं परित्यज्य इदानीं भूताग्नौ आगतः अस्ति पूर्वपक्षी। तस्यापि द्विलोकादिसम्बन्धो मन्त्रवर्णात् अवगम्यते। यो भानुना पृथिवीं द्याम् उत इमाम् आततानः रोदसी अन्तरिक्षम् इत्यादौ ऋग्वेदे। अथवा तच्छरीरायाः देवतायाः भवतु, भूताग्नि शरीरा या देवता, अभिमानी देवता, तस्याः महिमविशेषः महान् वर्तते इति कृत्वा ऐश्वर्ययोगात् द्विलोकाद्यवयवत्वं भविष्यति। कदाचित् तस्याः अग्न्यभिमानी देवतायाः विशिष्यैव किञ्चित् एतादृशं रूपं स्यात्, तन्न वारयितुं शक्यते। तस्मात् तथा वा भवतु। तस्मात् न परमेश्वरो वैश्वानर इति अत्रोच्यते। न तथा दृष्टुपदेशात्, सूत्रं पश्यतु। शब्दादिभ्यः अन्तःप्रतिष्ठानाच नेति चेन्न तथा दृष्टुपदेशात्। परमेश्वरे एतत् सर्वं विरुद्धम् इति तु न, प्रसिद्धा युक्तिरस्ति। तथा दृष्टिविधानं क्रियते, तथा दृष्टिरेव अत्र विधीयते। एतेन पूर्वपक्षिणां खण्डनं जातम् इति न, खण्डनं तु वक्तव्यम्। दृष्टिविधानम् अग्नौ भवतु इति इत्यपि स्यात् खलु। न इति चेत् पर्यन्तं पूर्वपक्षः। शब्दादिभ्यो अन्तःप्रतिष्ठानादि च अन्तःप्रतिष्ठानाच्च न इति चेत् न, एवं कः क्लेशः? स्पष्टं वर्तते पूर्वपक्षभागः कः इति।
आम् तस्य खण्डनं न इति पुनः पूर्वपक्षो वा इति चेत् न इति सिद्धान्तिनां वाक्यं शब्दादिभ्यः अन्तःप्रतिष्ठानाच्च अयं परमेश्वरो न इति पूर्वपक्षिणां वाक्यम् इति चेत् न इति सिद्धान्तिनां वाक्यम् अनन्तरं हेतुः अत्र उच्यते न तथा दृष्ट्युपदेशादिति न इति सिद्धान्तिनां वाक्यम् अतएव न इति उक्तं तथा दृष्ट्युपदेशादिति न शब्दादिभ्यः कारणेभ्यः परमेश्वरस्य प्रत्याख्यानं युक्तं कुतः तथा जाठर अपरित्यागेन दृष्ट्युपदेशात् इति जाठर अपरित्यागेन दृष्ट्युपदेशः क्रियते अत्र पश्यतु सिद्धान्ती किं वदति जाठराग्नेः कानिचित् लिङ्गानि अत्र वर्तन्ते परमेश्वरस्यापि लिङ्गानि अत्र वर्तन्ते तर्हि किं कर्तव्यम् इत्युक्ते परमेश्वरः इत्येव निर्णीयतां कोऽपि क्लेशो नास्ति तर्हि जाठराग्नेः परामर्शः किमर्थं कृतः इत्युक्ते जाठराग्नि अपरित्यागेन अत्र परमेश्वरदृष्टिः उपदिश्यते इति स्वीकुर्मः वस्तुगत्या सिद्धान्त जाठराग्नि अपरित्यागेन प्रतीकोपासनमित्यर्थः जाठराग्नि अपरित्यागेन सालग्राम अपरित्यागेन विष्णुचिन्तनम् इत्युक्ते सालग्रामत्वम् अविस्मृत्य प्रतीकोपासनं तस्मात् जाठराग्नि अपरित्यागेन अत्र द्विमूर्धत्वादिविशिष्टस्य परमात्मनः चिन्तनं जाठराग्नौ चिन्तनं जाठराग्नौ द्विमूर्धत्वादिविशिष्टस्य परमात्मनः चिन्तनं भवतु कः क्लेशः इति इदमेव उच्यते जाठर अपरित्यागेन दृष्ट्युपदेशात् परमेश्वरदृष्टिं जाठरे वैश्वानरे इह उपदिश्यते एवञ्च किं जातम् इदानीं वैश्वानरः जाठराग्निरेव वैश्वानरशब्दस्य अर्थः जाठराग्निः परन्तु परमात्मा अत्र उपास्यः परमात्मत्वेन जाठराग्निः उपास्यः एवं जाठरे वैश्वानरे न तथा न जाठरे इति एकं क्षणं वैश्वानरशब्दस्य अर्थः जाठराग्निः इति मास्तु इति चिन्तयामि जाठरे उपासनं परमात्मनः वैश्वानरशब्दस्य अर्थः जाठराग्निः इति न स्वीकृतमिति चिन्तयामि यतः सन्धिस्तु जाठरे वैश्वानरः इह उपदिश्यते इत्यपि पठितुं शक्यते खलु जाठरे वैश्वानरः परमात्मा इह उपदिश्यते मनो ब्रह्मेत्युपासीता इत्यादिवत् तथैव वैश्वानरः परमात्मा अस्तु मम तु वैश्वानरशब्दस्य अर्थः परमात्मा इति भवतु इति प्रथमतः यथा उक्तं तथा मास्तु जाठरे अग्नौ वैश्वानरः परमात्मा इह उपदिश्यते मनो ब्रह्मेत्युपासीता इतिवत् इति एका रीतिः अथवा जाठरवैश्वानरोपाधिः परमेश्वरः इह द्रष्टव्यत्वेन उपदिश्येत इति इदानीं किं भवति जाठरे परमेश्वरस्य उपासनम् इत्युक्ते जाठराग्नेरेव तदुपासनं भविष्यति प्रथमपक्षः त्यज्यते तत्र अस्वारस्य पूर्वकमेव त्यज्यते कुतः इत्युक्ते जाठरे वैश्वानरस्य परमात्मनः उपासनम् इत्युक्ते प्रतीकोपासनं किल विवक्षितं तर्हि तद् जाठरस्यैव उपासनं भवति इत्येव परमेश्वरत्वेन जाठरस्य द्विमूर्धत्वादिविशिष्टपरमेश्वरत्वेन रूपेण जाठराग्नेरुपासनमिति भविष्यति एवञ्च वाक्यानि योजयितुं शक्यन्ते परन्तु तथा मास्तु रीत्यन्तरं सालग्रामोपासनमेव आम् सालग्रामोपासनमित्येव उच्यते आम् विष्णुत्वेन सालग्रामोपासनम् इत्येव उच्यते प्रतीकोपासनं च तथैव अतः प्रतीकोपासनत्वम् अत्र न प्रतीयते अतः जाठर विशिष्य आलम्बननिर्देशादिकं तथा न कृतं तस्मात् किं कर्तव्यं नाम प्रतीकमेव तत् इति इत्यत्र तात्पर्यग्राहकं नास्ति इति प्रतीकमेव तत् इत्युक्ते तत्र द्वितीयान्तपदं
द्वितीयान्ततया निर्देशः इत्यादिकम् अपेक्षते तदा प्रतीकं तद् इति ग्रहीतुं शक्यते अत्र किं भवति जाठराग्नेः सूचकानि कानिचित् लिङ्गानि सन्ति तावदेव तस्मात् झटिति प्रतीकोपासनम् इति न वक्तव्यम् अथवा तस्मात् किं कुर्मः इत्युक्ते जाठरवैश्वानरोपाधिः परमेश्वरः इह द्रष्टव्यत्वेन उपदिश्येत इति किं वैलक्षण्यं जाठरत्वेन वैश्वानरत्वेन च वैश्वानरत्व उपहितः परमेश्वरः यथा तत्र ज्योतिश्चरणाभिधानात् इत्यस्मिन् अधिकरणे गायत्र्युपहितं ब्रह्म इति एकः व्यवहारः कृतः गायत्र्युपहितं ब्रह्म उपास्यम् इत्युक्ते गायत्र्यां ब्रह्मोपासनं न इदं ब्रह्मत्वेन गायत्र्युपासनमपि न किन्तु गायत्र्युपहितं किञ्चित् ब्रह्म इति एवं भवति तद्वत् जाठरत्व वैश्वानरत्वादिकं तत्र उपासने परमेश्वरस्य उपाधिः जाठरत्वेन जाठराग्नित्वेन वैश्वानरत्वेन परमेश्वरः चिन्तनीयः इति यौगिकार्थः कश्चन स्वीकर्तव्यः वैश्वानरत्वेन आम् जाठरत्वेन वैश्वानरत्वेन परमेश्वरः द्विमूर्धत्वादिना च रूपेण चिन्तनीयः एवं जाठरवैश्वानरोपाधिः परमेश्वरः इह द्रष्टव्यत्वेन उपदिश्येत अस्मिन् पक्षे सम्पदुपासनं भवति प्राधान्येन ई परमेश्वरस्य उपास्यता सिद्ध्यति प्रतीकोपासनपक्षे तन्न सिद्ध्यति इति कृत्वा अथवा इति पक्षान्तरम् अनुसृतम् मनोमयः प्राणशरीरो भारूप इत्यादिवत् पश्यतु उदाहरणं सर्वं खल्विदं ब्रह्म इत्यधिकरणे मनोमयः प्राणशरीरो भारूपः तत्र मनोमयत्वं परमेश्वरे चिन्तनीयं भारूपत्वं चिन्तनीयत्वेन उपदिष्टाः धर्माः भवन्ति तद्वत् अत्रापि जाठराग्नित्वम् इत्येवं धर्माः परमेश्वरे चिन्त्यन्तां क्लेशो नास्ति एवं कर्तव्यं यदि च इह परमेश्वरो न विवक्ष्येत केवल एव जाठराग्निः विवक्ष्येत पश्यतु पूर्वपक्षिणा उक्तरीत्या अत्र परमेश्वरस्य विवक्षामेव अकृत्वा केवलं जाठराग्निरेव अत्र विवक्ष्यते इति उच्यते चेत् न्याय्यं न भवति कुतः मूर्धैव सुतेजाः इत्यादेः विशेषस्य असम्भव एव स्यात् सम्भवः कथमपि न भवति यथा तु देवताभूताग्निव्यपाश्रयेणाप्ययं विशेषः उपपादयितुं न शक्यते तथा उत्तरसूत्रे वक्ष्यामः पूर्वपक्षिणा उक्तं सत्यं भोः जाठराग्निमादाय मूर्धैव सुतेजाः इत्यादिकं व्याख्यातुं न शक्यते इति मयापि अङ्गीकृतम् अत एव तत् त्यक्त्वा अभिमानिदेवता अथवा भूताग्निः सः द्विलोकेपि व्याप्तः सर्वत्र व्याप्तः इति उक्तं खलु अभिमानिदेवतायाः ऐश्वर्यविशेषयोगः वर्तते तस्मात् तदेव मया उक्तं किल इति चेत् तस्य उत्तरम् अग्रे वक्ष्यामः अत एव न देवता भूतञ्च तदर्थमेव सूत्रं वर्तते इति कृत्वा तत्र वक्ष्यामः यदि च केवल एव जाठरो विवक्ष्येत पुरुषे अन्तःप्रतिष्ठितत्वं केवलं तस्य स्यात् पश्यतु पुरुषे अन्तःप्रतिष्ठितं वेद इति वाक्यमस्ति इदं भवता योजयितुं शक्यते जाठराग्निपक्षे जाठराग्निः पुरुषस्य अन्तःप्रतिष्ठितः इति कृत्वा परन्तु तत्रैव पदान्तरं वर्तते पुरुषमपि चैनमधीयते वाजसेनैनः अत्र सूत्रं पश्यतु शब्दादिभ्योऽन्तःप्रतिष्ठानाच्च नेति चेन्न तथा दृष्टि उपदेशात् असम्भवात् इत्यस्य अर्थः व्याख्यातः द्विमूर्धत्वादिकं जाठरेऽग्नौ न सम्भवति इति कृत्वा जाठराग्निः अत्र न स्वीकर्तव्यः जाठराग्नेरुपासनमिदं न पुरुषमपि चैनमधीयते अस्य व्याख्यानं किं क्रियते पुरुषे अन्तःप्रतिष्ठितं त्वम् अत्र उक्तं तद् जाठराग्नौ सम्भवति परन्तु समाने प्रकरणे बृहदारण्यके अपि वैश्वानरोपासनं प्रस्तुतमस्ति तत्र किमस्ति पुरुषविधम् इति वर्तते पुरुषम् इत्यपि अस्ति पुरुषमपि चैनमधीयते वाक्यम् उदाहरन्ति स एषो अग्निर्वैश्वानरो यत् पुरुषः स यो हैतम् एतमेव अग्निं वैश्वानरं पुरुषविधं पुरुषे अन्तःप्रतिष्ठितं वेद एवञ्च त्रीणि विशेषणानि पुरुषे अन्तःप्रतिष्ठितत्वं पुरुषत्वं पुरुषविधत्वम् एतत्त्रयं शाखान्तरे पठितं वर्तते तर्हि पुरुषे अन्तःप्रतिष्ठितत्वं जाठराग्नौ सम्भवति पुरुषत्वं न सम्भवति पुरुषविधत्वं च न सम्भवति
पुरुषत्वं नाम पुरुषत्वम् इति अर्थः। पुरुषविधत्वं नाम पुरुषस्य यादृशः आकारः तादृश आकारवत्वम्। एतत् सर्वं तत्र जाठराग्नौ न सम्भवति इत्यर्थः। इतः परं सूत्रे पाठस्य वैलक्षण्यं पुरुषमपि चैनमधीयते इति सूत्रं पठितं किल। ये तु पुरुषविधमपि चैनमधीयते इति सूत्रावयवं पठन्ति। केचन द्वैधा पाठः अस्ति सूत्रस्य, पुरुषविधमपि चैनमधीयते इत्यपि सूत्रपाठः। तस्मिन् पाठे तेषाम् एषः अर्थः, तेषां तैः कथं व्याख्यानं कर्तव्यं सूत्रव्याख्यानम् इत्युक्ते केवलजाठरपरिग्रहे पुरुषे अन्तःप्रतिष्ठितत्वं केवलं स्यात् न पुरुषविधत्वं, पुरुषविधमपि चैनमधीयते वाजसनेयिनः इति सूत्रार्थः वक्तव्यः। पुरुषविधं पुरुषे अन्तःप्रतिष्ठितं वेद इति। पुरुषविधत्वञ्च प्रकरणात् यदधिदैवतं द्विमूर्धत्वादि पृथिवीप्रतिष्ठितत्वान्तं यच्च अध्यात्मं प्रतिष्ठितं द्विमूर्धत्वादि चुबुकप्रतिष्ठितत्वान्तं तत्परिगृह्यते इति। नाम पुरुषसदृशं रूपं मूर्धानं प्रदर्श्य मूर्धा द्विलोकः चुबुकम् इदम् एतत् तत् इत्येवं रूपेण पुरुषस्य स्वरूपं पुरुषसदृशं रूपं यद्वर्ण्यते तत् अत्र जाठराग्नौ न सङ्गच्छते इति योजनीयम्। अत एव न देवता भूतञ्च यत् पुनरुक्तं भूताग्नेरपि मन्त्रवर्णे द्विलोकादिसम्बन्धदर्शनात् मूर्धैव सुतेजाः इत्याद्यवयवकल्पनं तस्यैव भविष्यति। तच्छरीरायाः देवताया वा ऐश्वर्ययोगात् देवतायाः वा सम्भवति ऐश्वर्ययोगात् इति तत्परिहर्तव्यं। पश्यतु, इदं द्विमूर्धत्वादिविशिष्टं रूपं देवतायाः सम्भवति ऐश्वर्ययोगात्, भूताग्निरपि सम्भवति सर्वव्याप्तत्वात् इत्यादि यदुक्तम् अत्रोच्यते। अतः परमेश्वरस्यैव रूपमिदं वर्ण्यते इति कथं सङ्गच्छते इति चेत् अत्रोच्यते। अत एव उक्तेभ्यो हेतुभ्यः न देवता वैश्वानरः तथा भूताग्निरपि न वैश्वानरः न हि भूताग्नौ औष्ण्यप्रकाशमात्रात्मकस्य द्विमूर्धत्वादिकल्पना उपपद्यते। विकारस्य विकारान्तरात्मत्व असम्भवात् तथा देवतायाः सत्यप्यैश्वर्ययोगे न द्विमूर्धत्वादिकल्पना सम्भवति अकारणत्वात् परमेश्वराधीन ऐश्वर्यत्वाच्च। किं कृतं कल्पने औचित्यं द्रष्टव्यमिति। परमेश्वरस्य सर्वकारणत्वात् तस्य यः कश्चित् उपाधिः अनायासेन कल्पयितुं शक्यते। तत्र भूताग्नेस्तु द्विमूर्धत्वादिकं कल्पनीयं चेत् कल्पयितुं न शक्यते इति न, प्रातिभासिकमेव कल्पनं तत्रापि। परमेश्वरेपि प्रातिभासिकमेव, परन्तु परमेश्वरस्य सर्वकारणत्वप्रयुक्तं सर्वतादात्म्यमस्ति इति कृत्वा परमेश्वरे तत् कल्पनं वेगेन कर्तुं शक्यते। भूताग्नौ तथा न, भूताग्नौ अत्यन्तं बुद्धिपूर्वकं श्रमेण कल्पनीयमस्ति। कुतः सः विकारभूतः, सर्वकारणं न। विकारस्य विकारान्तरात्मत्वासम्भवात् एकस्य विकारस्य विकारान्तरात्मत्वं कृत्रिमकल्पनम्, अत्यन्तं कृत्रिमकल्पनं भवति। अयं पदार्थः एतदात्मकः कल्पनीयः, अयं कश्चन पुरतो विद्यमानः कश्चन विकारपदार्थः, अयम् एतदात्मकः इदं प्रदर्श्य मया अयं घटः इति चिन्त्यतां, पुस्तकं प्रदर्श्य अयं घटः इति चिन्त्यताम् इत्युक्ते कृत्रिमचिन्तनं खलु इदम्, अत्यन्तम् आहार्यचिन्तनं भवति। मृदः सर्वकारणस्य घटात्मकत्वं चिन्त्यतां, तत्र शरावात्मकत्वं चिन्त्यताम् इत्युक्ते यथा चिन्तने कल्पने स्वारस्यं भवति तद्वन्न भवति। मृद् इत्युक्ते कीदृशः, घटात्मक एव। वस्तुगत्या घटात्मको न, घटस्तु मृदात्मकः, परन्तु किञ्चित् विशेषमादाय तदात्मकत्वं यदा चिन्तनीयम् इति उपदिश्यते। विवर्तकारणत्वपक्षेपि तत्र इदमवच्छिन्नचैतन्यं रजतम् इति बुद्धिपूर्वकं चिन्त्यते, रङ्गम् इति चिन्त्यते, तत् सर्वस्य विवर्तकारणम् इति स्थिते विवर्तोपादानत्वमेव अस्तु।
परमेश्वरस्य तस्य सर्वं कार्यमिति कृत्वा किञ्चित् कार्यम् उपाधित्वेन परिकल्पयितुं लाघवं वर्तते, न तु विकारस्य स्वयमेव विकारभूतस्य विकारान्तरात्मकत्वकल्पनापेक्षया औचित्यं तत्र अस्ति इति कृत्वा तद् भूताग्निपक्षस्त्यज्यते। देवतात्मपक्षोपि एवमेव त्यक्तव्यः। कुतः? यद्यपि तस्य ऐश्वर्ययोगः भवति, परन्तु तस्य ऐश्वर्यं परमात्मा अधीनं खलु ऐश्वर्यं। तर्हि यदधीनम् अस्य ऐश्वर्यं तस्यैव तत् कल्प्यतां, तत्रापि औचित्यमेव कारणं परमेश्वरपक्षस्य स्वीकारे। अकारणत्वात् परमेश्वराधीन ऐश्वर्यत्वाच्च आत्मशब्दासंभवश्च सर्वेषु पक्षेषु स्थित एव। अकारणत्वं देवतायाः अपि सर्वजगत्कारणत्वं नास्ति, तस्याः विशिष्य ऐश्वर्ययोगः वर्तते। तादृश ऐश्वर्ययोगेन कदाचित् सा तादृशं रूपं गृह्णीयादपि तावदेव। परमेश्वरस्य तु स्वभावतः सर्वकारणत्वं वर्तते इति कृत्वा, अनादिकालात् वर्तते इति कृत्वा तदेव स्वाभाविकं चिन्तयितुं शक्यम् इति चिन्तनमेव यद्यपि विधीयते, तथापि कुत्र किं चिन्तनीयमिति औचित्येन आलोचनीयमिति यत्र यत्र कुत्रापि यत्किमपि भवतु इति न। तस्मात् परमेश्वरपक्षस्य निर्णयः सम्भवति इति। आत्मशब्दासंभवश्च सर्वेषु पक्षेषु स्थित एव। आत्मा इति वर्तते। आत्मा इत्युक्ते को न आत्मा किं ब्रह्म। आत्मैक्यम् आत्मैक्येन आलोचयितुं शक्यं स्वरूपं तद्भवेत्। तर्हि भूताग्निर्न, देवता अपि न। परमेश्वरेण खलु आत्मैक्यं चिन्तनीयं, न तु जीवान्तरेण सह। देवता तु जीवान्तरम् इति कृत्वा आत्मशब्द असंभवश्च सर्वेषु पक्षेषु स्थित एव। एतावत् जातम्। इतः परं वस्तुगत्या विषयः जातः। इतः परं साक्षादप्यविरोधं जैमिनिः उपपत्तिमेव प्रकारान्तरेण उपपत्तिं वदति। एतावत्पर्यन्तं किमुक्तं? जाठराग्निुपहितः परमात्मा अत्र उपास्यः। ततोपि दुर्बलपक्षः उक्तः। जाठराग्निरेव द्विमूर्धत्वादिविशिष्टपरमेश्वरत्वेन रूपेण चिन्तनीयः प्रथमपक्षः। एतत् सर्वं मुख्यसिद्धान्तो नास्ति चेदपि सिद्धान्तिनाम् एव अवान्तरपक्षाः भवन्ति। सिद्धान्ते एव एते सर्वे अमुख्यपक्षत्वेन स्वीकृताः। परमेश्वरत्वेन रूपेण द्विमूर्धत्वादिविशिष्टपरमेश्वरत्वेन रूपेण जाठराग्नेः उपासनमिदम् एकः पक्षः। वैश्वानरस्तु परमात्मा एव। वैश्वानरस्तु परमात्मा एव। स च कीदृशः? द्विमूर्धत्वादिविशिष्टश्चिन्तनीयः। द्विमूर्धत्वादिविशिष्टः सः परमेश्वरः प्रथमतः चिन्तनीयः। सः अयमेव इति जाठराग्निश्चिन्तनीयः इति एकः प्रकारः। तं प्रकारं परित्यज्य द्विमूर्धत्व वैश्वानरत्वादिविशिष्टः परमेश्वरश्चिन्तनीयः इति जाठराग्नेः इदानीं कथा नास्त्येव। जाठराग्नित्वेन परमेश्वरश्चिन्तनीयः। तर्हि परमेश्वर एव अयं चिन्त्यः। द्वितीयपक्षे जाठराग्नेः उपासनमिदं न, किन्तु परमेश्वरस्य एव उपासनम्। इदानीं तृतीयपक्षः साक्षादप्यविरोधं जैमिनिः। पूर्वं जाठरादिप्रतीको जाठराग्नि उपाधिको वा परमेश्वरः इत्युक्तम् अन्तःप्रतिष्ठितात्वाद्य अनुरोधेन एवम् उक्तं किल? इदानीं तु विनैव प्रतीकोपाधिकल्पनाभ्यां साक्षादपि परमेश्वरोपासनपरिग्रहे न कश्चित् विरोध इति जैमिनिराचार्यो मन्यते। जैमिनेः पक्षः अत्र पूर्वपक्षो न, तद् स्वस्य सम्मतमित्येव। जैमिनिः इत्यागतमिति कृत्वा अयं त्याज्यः पक्षः इति न। जैमिनिः व्यासस्य शिष्यः इति उच्यते। एवं कथायां वर्तते। तर्हि तत् ममापि सम्मतम् इत्येव। जैमिनिनां यदुक्तं तत् ममापि सम्मतम् इत्यभिप्रायेणैव अत्र उल्लेखनं कृतमस्ति। किमुक्तं जैमिनिना इत्युक्ते अत्र जाठराग्निः प्रतीकं न, उपाधिरपि न। किं तर्हि? विनैव प्रतीक उपाधिकल्पनाभ्यां प्रतीककल्पनं वा उपाधिकल्पनं च विना साक्षादपि परमेश्वरोपासनपरिग्रहे न कश्चित् विरोधः। परमेश्वर एव अत्र उपास्यः। जाठराग्नेः
वार्ता एव नास्ति इति। एवं जाठराग्नेः अत्र सम्बन्धः एव नास्ति, किमर्थं जाठराग्निरानीयते भवता इति। ओहो तत्र जाठराग्नेः लिङ्गानि सन्ति इति पूर्वपक्षी पृच्छेत्, तस्य समाधानं वदति इदानीं जैमिनिः। ननु जाठराग्नि अपरिग्रहे अन्तःप्रतिष्ठितत्ववचनं शब्दादीनि च कारणानि विरुध्येरन् शब्दादिभ्यः अन्तःप्रतिष्ठितत्वाच्च इति पूर्वपक्षिणा पृष्टं खलु, तस्य का गतिः इदानीम्? अत्रोच्यते अन्तःप्रतिष्ठितत्ववचनं तावन् न विरुध्यते। प्रथमतः अन्तःप्रतिष्ठितत्वं नाम तद् विरुध्यते वा? न, परमेश्वरस्य अन्तः तत्र नियामकत्वेन अन्तर्यामित्वेन प्रतिष्ठितत्वमस्ति तत्र। एवम् अन्तः बहिश्च वर्तते, बहिरपि अस्ति अन्तः अपि अस्ति खलु, अतः क्लेशो नास्ति। अन्तःप्रतिष्ठितत्ववचनं तावन्न विरुध्यते। न हि इह पुरुषविधं पुरुषे अन्तःप्रतिष्ठितं वेद इति जाठराग्न्यभिप्रायेण इदमुच्यते। तस्य अप्रकृतत्वात् जाठराग्नेः प्रकृतत्वमेव नास्ति इदानीम्। असंशब्दितत्वाच्च तस्य वाचकशब्दोऽपि नास्ति। जाठराग्नेः अत्र शब्द एव नास्ति। कथं तर्हि? यत् प्रकृतं मूर्धादिच उपकान्देषु पुरुषावयवेषु पुरुषविधत्वं परिकल्पितं तदभिप्रायेण इदमुच्यते। पुरुषविधं पुरुषे अन्तःप्रतिष्ठितं वेद इति इत्यस्य अभिप्रायकः अत्र असंशब्दितत्वात् इत्यनेन अयं शब्दः यः वर्तते वैश्वानरशब्दः, सः भूताग्नौ प्रसिद्धः नास्ति इति न, परन्तु सः शब्दः भूताग्निपरः न अत्र ग्राह्यः। व्याख्यानं कृत्वा यदा नीयते विश्वश्चायं नरश्च जीवः इत्यपि कर्तुं शक्यते। वैश्वानरः अत्र अग्रे वक्ष्यति। कथं तर्हि यत् प्रकृतं मूर्धादिचिबुकान्तेषु पुरुषावयवेषु मूर्धा चक्षुः एवं रीत्या चिबुकपर्यन्तं, चिबुकं नाम इदम्, एतावत्पर्यन्तेषु भागेषु इदानीम् उपासनं कर्तव्यमस्ति। तर्हि पुरुषविधत्वं कल्पितं तदभिप्रायेण इदमुच्यते। पुरुषविधत्वं परिकल्पितम् इदानीं परमेश्वरस्यैव इदम् उपासनं। परमेश्वरस्य कथम् उपासनं? पुरुषविधत्वं परिकल्प्य उपासनं। कथं पुरुषविधत्वपरिकल्पनं? मूर्धा चक्षुः इत्यादि रूपवर्णनेन पुरुषविधत्वं परमात्मनि प्रकल्प्य उपासनं कर्तव्यम् इति लभ्यते किल। तदभिप्रायेण वैश्वानरशब्दः योजनीयः इति। पुरुषविधत्वं कल्पितं यत् प्रकृतं कल्पितं कल्पनं वर्तते। आम्, पुरुषाविधेषु कल्पितं पुरुषविधत्वं न, पुरुषावयवेषु मूर्धादिचिबुकान्तेषु पुरुषविधत्वं कल्पितं सत्यं, तथैव सत्यं पुरुषविधत्वं पुरुषावयवेषु कल्पनेन पुरुषविधत्वं प्राप्तम् इति वाक्यं योजयितुं क्लेशः अस्ति वा? यत् प्रकृतं मूर्धादिच उपकान्देषु पुरुषावयवेषु पुरुषविधत्वं कल्पितं तथैव लिखितम्। सम्पादनद्वारा इति पुरुषविधत्वं पूर्ववत् अस्य व्याख्यानं रत्नप्रभायां न कृतम्। मूर्धादिचुबुकान्तेषु अवयवेषु चिन्तनत् पुरुषावयवेषु चिन्तनेन परमात्मनः पुरुषविधत्वं कल्पितं। कुत्रचित् व्याख्याने योजनान्तरमस्ति वा इति पश्यामि। विषयस्तु स एव भवतु, पङ्क्तियोजने एव संशयः। तदभिप्रायेण इदमुच्यते पुरुषविधं पुरुषे अन्तःप्रतिष्ठितं वेद इति। यथा वृक्षे शाखां प्रतिष्ठितां पश्यति तद्वत् इति। वृक्षे शाखा प्रतिष्ठिता इत्युच्यते खलु। शाखायां शाखा अवयवः, शाखादिषु अवयवेषु वृक्षप्रतिष्ठिता इति वक्तव्ये वृक्षे शाखा प्रतिष्ठिता इत्युच्यते खलु। तद्वत् मूर्धादिषु उपकान्देषु भागेषु परमात्मा प्रतिष्ठितः। कथं? परमात्मनि मूर्धादिषु उपकान्तत्वं मूर्धादिकं कल्पितम् इति कृत्वा
पुरुषविधत्वेन परमात्मा कल्पितः इति कृत्वा परमात्मा इदानीम् अत्र सम्पादितः मूर्धादिचुपुकान्तेषु सम्पादितः चिन्तनेन इति कृत्वा शाखायां वृक्षे शाखा तिष्ठति इतिवत् योज्यताम्। वृक्षे शाखां प्रतिष्ठितां पश्यति तद्वत् अत्र पुरुषविधत्वम् अन्तःप्रतिष्ठितत्वं च यतः पुरुषविधत्वं परमात्मनि अस्ति कल्पनद्वारा अतः शरीरे प्रतिष्ठितत्वमस्ति एवं रीत्या योजयितुं शक्यते। अथवा यः प्रकृतः परमात्मा अध्यात्मम् अधिदैवतं च पुरुषविधत्वोपाधिः तस्य यत् केवलं साक्षिरूपं तदभिप्रायेण इदमुच्यते पुरुषे अन्तःप्रतिष्ठितं वेद इति। इदं किम् इत्युक्ते यः प्रकृतः परमात्मा अध्यात्मम् अधिदैवतं च पुरुषविधत्वेन पुरुष आकारेण पुरुषविधत्वोपाधिः पुरुषविधत्वम् औपाधिकं प्रकल्प्य यः परमात्मा इदानीम् उपास्यत्वेन अस्माभिः अत्र व्यवस्थाप्यते सः अन्तःप्रतिष्ठितः इत्यस्य कोऽर्थः साक्षिरूपेण इति। यत् केवलं साक्षिरूपं तदभिप्रायेण इदमुच्यते पुरुषे अन्तःप्रतिष्ठितं वेद। पुरुषस्तु इदानीं विशिष्टः पुरुषशब्देन एतादृश उपाधिविशिष्टः परमात्मा स्वीकर्तव्यः। अथवा इत्यस्य पक्षभेदः ज्ञातव्यः। विशिष्टे शुद्धं प्रतिष्ठितम् इत्युक्ते कोऽर्थः? विशिष्टे शुद्धम् अन्तर्गतं शुद्धे विशिष्टं कल्पितम् इत्येव विषयः। परन्तु विशिष्टान्तर्गतं शुद्धम् इति वदामः खलु, तद्वदिदं योजनीयं, तद्वद् योजनीयम् इत्याशयः। उपाधिविशिष्टे परमात्मनि शुद्धं वर्तते, शुद्धं प्रतिष्ठितं, विशिष्टस्य अन्तः शुद्धं वर्तते इति वदामः खलु। विशेषणांशपरित्यागे शुद्धं वर्तते इतिवद्वा अन्तःप्रतिष्ठितत्वं योज्यताम्। पुरुषविधत्वोपाधिः तस्य यत् केवलं साक्षिरूपं शुद्धं रूपं तदभिप्रायेण इदमुच्यते। किमुच्यते? अन्तःप्रतिष्ठितं वेद इति। तस्य अन्तः सूक्ष्मरूपेण वर्तते शुद्धरूपम् एवं व्याख्यानं क्रियताम् इति। निश्चिते च पूर्वापर आलोचनविषयेन अत्र एतत् सर्वं व्याख्याभेदः सम्यक् अवधारणीयः, अन्यथा सर्वं किं वैलक्षण्यं किमित्येव अवगन्तुं न शक्येत पश्चात्। निश्चिते च पूर्वापरालोचनवशेन परमात्मपरिग्रहे एवं रीत्या पूर्वापरपर्यालोचनेन निश्चिते सति तद्विषय एव वैश्वानरशब्दः केनचित् योगेन विधि वर्तिष्यते। एवञ्च वैश्वानरशब्दः भूताग्नौ रूढः इति भवता उच्यते। सत्यं, भूताग्नौ प्रसिद्धिरस्ति, नाम जाठराग्नौ प्रसिद्धिरस्ति, भूताग्नौ न, जाठराग्नौ वैश्वानरशब्दस्य प्रसिद्धिरस्ति। भूताग्नौ रूढिः कापि नास्ति, जाठराग्नौ वर्तते, परन्तु जाठराग्नेः इह इदं नास्ति इत्युक्तम्। अन्यानि लिङ्गानि बहूनि न सङ्गच्छन्ते, तस्य द्विमूर्धत्वादिकं न सङ्गच्छते। इदानीं परमेश्वरपरिग्रहे निश्चिते वैश्वानरशब्दोऽपि परमेश्वरपरतया योगेन नेतव्यः, योगेन नेतव्यः। यद्यपि प्रयोगो वर्तते, लोके तु रूढिर्नास्ति इति चिन्तयामः, योगेन नेतव्यः। कथम् इति उच्यते? विश्वश्चायं नरश्च इति। विश्वेषां वा अयं नरः, विश्वे वा नराः अस्य इति वैश्वानरशब्दः वैश्वानरः परमात्मा सर्वात्मत्वात्। कथं व्याख्यानभेदः पश्यतु। विश्वश्चायं नरश्च, विश्वानरः, विश्वानर एव वैश्वानरः। इदानीं सर्वात्मत्वात् विश्वश्चायं नरश्च इति युज्यते। विश्वं विष्णुर्वषट्कार, विश्वं विष्णु इति उच्यते। सर्वात्मकत्वात् विश्वश्चायं नरश्च इति विश्वानरः, विश्वानर एव वैश्वानरः। एका व्युत्पत्तिः। अन्या व्युत्पत्तिः विश्वेषां वा अयं नरः। इदानीं नरशब्दस्य नेता इत्यर्थः। विश्वेषाम् अयं नेता, नियन्ता इत्यर्थे विश्वानरः, विश्वानर एव वैश्वानरः। अथवा विश्वे वा नराः अस्य, विश्वे नराः अस्य
विश्वे सर्वे नराः प्राणिनः अस्य अस्य नियम्याः अस्य एतत्सम्बन्धिनः इति एवं क्रियतां विश्वानरः परमात्मा सर्वात्मत्वात् अस्तु विश्वानरः इति शब्दः आगतः विश्वानरः वैश्वानरः इति कर्तव्यं विश्वानर एव वैश्वानरः तद्धितप्रत्ययः तत् स्वार्थे ष्यञ् भवेत् ष्यञ् स्वार्थे ष्यञ् स्वार्थे भवति अण् भवति वा ष्यञ् भवति चेत् अन्ते इदं भवति किं भवति वैश्वानर्य इति स्यात् वैश्वानर्य इति किमपि आदिवृद्धिस्तु भवति अण् प्रत्ययः अण् प्रत्ययः वैयाकरणः आगच्छति खलु तद्वत् आदिवृद्धिर्भवति किं नीत्वा नीत्वाद् वा नीत्वा आदिवृत्ति अचो निरिति इति आदिवृद्धिः भवति तद्धितेष्वचामादेः स्वार्थे अण् प्रत्ययः इति वक्तव्यं तद्धितः अनन्यार्थः तदेव उक्तं तद्धितः अयम् अण् प्रत्ययः तद्धितप्रत्ययः सः अनन्यार्थस्वार्थः इति राक्षसवायसादिवत् रक्ष एव राक्षसः वय एव वायसः रक्षः इति शब्दस्य यः अर्थः स एव राक्षसः वयः इति पक्षी स एव वायसः इति वत् अग्निशब्दोऽपि अणीयत्वादि अग्रणीत्वादियोग अग्रन्मयति इति अग्निः अग्रन्मयति इति निरुक्तकारेण उक्ता व्युत्पत्तिः अग्रन्मयति इति अग्निः अग्रशब्दस्य कर्मफलम् इत्यर्थः कर्मफलं प्रापयति इत्यादि अर्थयोगेन निरुक्तकारेण अग्निशब्दः एवं व्युत्पादितः अस्ति वैयाकरणव्युत्पत्तिर्न निरुक्तकाराणां व्युत्पत्तिः अग्निशब्दोऽपि अग्रणीत्वादियोगात् योगाश्रयणेन परमात्मविषयः एव भविष्यति अग्निशब्दस्य भूताग्नौ रूढत्वेपि परमात्मपरतया नेतुं शक्यते अस्ति नीयते अवश्यं अग्निमीळे इत्यत्रापि कुर्वन्ति परमात्मपरतया अर्थं वर्णयन्ति भविष्यति गार्हपत्यादिकल्पनं इदानीं गार्हपत्यादिकल्पनं कृतं त्रेता त्रित्वकल्पनं त्रेताग्निकल्पनं कृतमस्ति तत् कथम् इत्युक्ते गार्हपत्यादिकल्पनं प्राणाहुत्या अधिकरणत्वञ्च परमात्मनोपि सर्वात्मत्वात् उपपद्यते परमात्मनः सर्वात्मत्वात् तदपि उपपद्यते कल्पने कः क्लेशः इति परमात्मपरत्वम् आनीतं कथं पुनः परमेश्वरपरिग्रहे प्रादेशमात्रश्रुतिरुपपद्यते इति पुनः शङ्का प्रादेशमात्रम् इत्यस्ति अधिकरणम् अग्रे अग्रे गच्छति अङ्गुष्ठमात्रः इति अन्यत्र कठोपनिषदि तत्रापि तथैव परिमाणे मात्रच प्रत्ययः अत्रापि तथैव प्रादेशमात्रम् इत्यस्ति तत् कथं योजनीयम् इति तत्र त्रीणि मतानि इदानीं अत्र उपासनप्रकारस्तु जातः इतः परं प्रादेशमात्रत्वम् इति कथं योजनीयम् इत्यत्र अभिव्यक्तेरित्याश्मरथ्यः अनुस्मृतेर्बादरिः सम्पत्तेरिति जैमिनिस्तथा हि दर्शयति इति त्रयाणाम् आचार्याणां पक्षाः उच्यन्ते एतत् सर्वं खण्डनार्थं न यथा कथञ्चित् योज्यताम् इत्यत्र आश्मरथ्यः आचार्यः एवं मन्यते अनुस्मृतेर्बादरिः एवं मन्यते सम्पत्तेरिति जैमिनिः बादरिः नाम बादरायणो न अन्यः कश्चन आचार्यः एतत् सर्वं सम्मत्यर्थमेव परमेश्वरपक्षस्तु निर्णीतः इतः परं तत्र योजने क्लेशो नास्ति बहुभिः आचार्यैः बहुधा उच्यते यः कोऽपि पक्षः स्वीक्रियताम् इति रूपेण अनुज्ञां ददाति महान् दोषो नास्ति वा एवम् आम् एवम् वस्तुगत्या एतत् सर्वम् अत्यन्तं कठिनम् अधिकरणं कठिनं नाम एवं यदा भाष्यं दृश्यते जातं परन्तु यदा दीक्षितेन्द्रादयः प्रविशन्ति तदा सः पूर्वपक्षः जाढराग्निः त्यक्तुमेव न शक्यते इति करिष्यति बहुधा विचार्यते अत्र एतावता निर्णयः कर्तुं न शक्यते इति उपरि बहु आनयति
अस्तु इदानीं भाष्ये एव अस्माकं तात्पर्यम् अभिव्यक्तेरित्याश्मरथ्यः अतिमात्रस्यापि परमेश्वरस्य प्रादेशमात्रत्वम् अभिव्यक्तिनिमित्तं स्यात् तत्र अभिव्यक्तिः प्रादेशमात्रेण सह अभिव्यक्तः भवति परमेश्वरः बहुधा अस्माभिः श्रुतम् अतः क्लेशो नास्ति अभिव्यज्यते किल प्रादेशमात्रपरिमाणः परमेश्वरः उपासकानां कृते इति उपासकानां कृते एवं परिच्छिन्नपरिमाणत्वेन सह अभिव्यक्तः वर्तते प्रदेशेषु वा हृदयादिषु उपलब्धिस्थानेषु विशेषेण अभिव्यज्यते प्रदेशेषु वा हृदयादिषु उपलब्धिस्थानेषु विशेषेण अभिव्यज्यते अतः परमेश्वरेपि प्रादेशमात्रश्रुतिः अभिव्यक्तेः उपपद्यते इत्याश्मरथ्यः आचार्यो मन्यते अनुस्मृतेर्बादरिः प्रादेशमात्रहृदयप्रतिष्ठेन प्रादेशमात्रं यद् हृदयं तत्प्रतिष्ठेन वा अयं मनसा अनुस्मर्यते उपासकानां कृते अभिव्यक्तः इति कृत्वा प्रादेशमात्रः अथवा प्रादेशमात्रत्वेन स्मर्यते अनुस्मर्यते तेन प्रादेशमात्रः इत्युच्यते इति उक्तं तस्य विरुद्धपक्षः अयं न तथा वा भवतु अथवा तथा अनुस्मर्यते इति कृत्वा एवम् इति उच्यते इत्युक्ते एतत् सर्वं पूर्वपक्षः सिद्धान्तः इत्यादिकं नास्ति एवमेव विरोधोऽपि नास्ति परस्परविरोधोऽपि नास्ति एवं वा तावदेव यथा प्रस्थमिता यवाः प्रस्थाः इत्युच्यन्ते तद्वत् प्रस्थमिता प्रस्थ इति परिमाणं तेन मिता परिमिता यवाः प्रस्थाः इत्युच्यन्ते द्रोणो व्रीहिः इत्युच्यते खलु द्रोणपरिमाणपरिच्छिन्नो व्रीहिः इत्यर्थे तद्वत् यद्यपि च नाम एवं चिन्त्यते इति तस्य किं भवति द्रोणो व्रीहिः प्रस्थमिता यवाः इत्यादौ प्रस्थाः यवाः इत्यादौ किं भवति तस्य पात्रस्य यत् परिमाणं तत् परिमाणवत्वेन सह चिन्त्यते व्रीहिः एवं किल यद्यपि च यवेषु स्वगतमेव परिमाणं प्रस्थसम्बन्धात् व्यज्यते तत्र किं भवति यवेषु प्रस्थमितेषु यवेषु वस्तुगत्या नियतम् एकं परिमाणमस्ति तत् किं परिमाणमिति वयं न जानीमः यदा एवं यवाः यदा प्रसारिताः भवन्ति भूमौ कियत् परिमाणमस्ति इदम् इति न जानीमः तदा प्रस्थाख्ये तत्र पात्रविशेषे यदा स्थापयामः तदानीं तत्र वस्तुगत्या तत्र प्रागेव तदेव परिमाणमस्ति तत् परिमाणम् इदानीं पात्रेण व्यज्यते इति वक्तव्यं तर्हि स्वगतं परिमाणम् एव व्यज्यते पात्रेण इति किल आयातं तद्वत् अत्र कथं भवति परमात्मनः किं स्वगतं किमपि परिमाणमस्ति वा यत् हृदयादि न व्यज्यते एवं वक्तुं शक्यते वा न शक्यते खलु इति शङ्का यद्यपि च यवेषु स्वगतमेव परिमाणं सम्बन्धात् व्यज्यते प्रस्थसम्बन्धात् व्यज्यते न च इह परमात्मगतं किञ्चित् परिमाणमस्ति यद् हृदयसम्बन्धात् व्यज्येत तथापि किं प्रयुक्तायाः प्रादेशमात्रश्रुतेः सम्भवति यथा कथञ्चित् अनुस्मरणम् आलम्बनमित्युच्यते तथापि अस्माभिः चिन्तयितुं शक्यन्ते तावदेव इति स्वगतं परिमाणं व्यज्यते इति न वैलक्षण्यमस्ति तथापि चिन्तनमात्रेण चिन्तनस्य विषयो भवति तावन्मात्रेण इदं स्वीकर्तव्यं प्रादेशमात्रत्वेन वा अयं अप्रादेशमात्रः अपि अनुस्मरणीयः प्रादेशमात्रश्रुत्य अर्थवत्तायै प्रादेशमात्रश्रुतेः अर्थवत्तायै अप्रादेशमात्रोऽपि प्रादेशमात्रत्वेन अनुस्मरणीयः नाम उपासनार्थं चिन्तनम् उच्यते एवम् अनुस्मृतिनिमित्ता परमेश्वरे प्रादेशमात्रश्रुतिः इति बादरिराचार्यो मन्यते कश्चिदन्यः आचार्यः आम् नाम यत्र परमात्मा उपास्यते तद्गतपरिमाणं तत्र चिन्त्यते हृदयादीनां प्रादेशमात्रत्वं परमात्मनि अनुस्मर्यते इति सम्पत्तेरिति जैमिनिस्तथा हि दर्शयति जैमिनेः मतं सम्पत्तिनिमित्ता वा स्यात् प्रादेशमात्रश्रुतिः कुतः तथा हि समानप्रकरणं वाजसनेयी ब्राह्मणं द्विप्रभृती पृथिवीन्
पृथ्वीपर्यन्तान् त्रैलोक्यात्मनो वैश्वानरस्य अवयवान् अध्यात्ममूर्धप्रभृतिषु चुबुकपर्यन्तेषु देहावयवेषु सम्पादयत् प्रादेशमात्रसम्पत्तिं परमेश्वरस्य दर्शयति। अत्र अस्माभिः पूर्वापेक्षया किं वैलक्षण्यम् इत्युक्ते परमेश्वरः हृदये खलु चिन्तनीयः, तस्मात् हृदयस्य परिमाणम् अत्र आरोप्यताम् इत्यपि नापेक्षते। बुद्धिपूर्वकम् अत्र सम्पादनम् अत्र विवक्षितमस्ति इति। उपासनार्थं चिन्तनमेव, परन्तु श्रुतिरेव प्रादेशमात्रे शरीरभागे परमेश्वरस्य सम्पादनं करोति, कृत्वा प्रदर्शयति, अनन्तरं प्रादेशमात्रमिति वदति। तर्हि का चिन्ता भवतां प्रादेशमात्रत्वयोजने इति जैमिनिराचार्यः वदति। पश्यन्तु, समाने प्रकरणे वाजसनेयिनां बृहदारण्यके ब्राह्मणं नाम शतपथब्राह्मणं तत्र किमस्ति, तत्रापि वैश्वानरविद्या उपदिष्टा वर्तते। तत्र द्विप्रभृतीन् पृथिवीपर्यन्तान् त्रैलोक्यात्मनो वैश्वानरस्य अवयवान् द्विप्रभृतीन् पृथिवीपर्यन्तान् त्रैलोक्यात्मनो वैश्वानरस्य अवयवान् किं करोति, मूर्धप्रभृतिषु चुबुकपर्यन्तेषु देहावयवेषु सम्पादयत्, उपासनार्थं चिन्तनार्थम् उपदिशत्, प्रादेशमात्रसम्पत्तिं परमेश्वरस्य दर्शयति। प्रादेशमात्रमिव ह वै देवाः सुविदिताः इत्यस्ति वा, अपेक्षते, सुविदिताः अभिसम्पन्नास्तथा नु व एतान् वक्ष्यामि यथा प्रादेशमात्रमेव अभिसम्पादयिष्यामीति स होवाच मूर्धानमुपदिशन्। पश्यतु, मूर्धानमुपदिशन्नुवाच, स्वकीयं मूर्धानम् एतत् मूर्धानमुपदिशन्नुवाच एष वा आतिष्ठा वैश्वानर इति, चक्षुषी उपदिशन्नुवाच एष वै सुतेजा वैश्वानर इति, नासिके उपदिशन्नुवाच एष वै पृथग्वर्त्मात्मा वैश्वानर इति, मुख्यमाकाशमुपदिशन्नुवाच मुख्यमाकाशं नाम मुखे भवम् आकाशम् उपदिशन्नुवाच एष वै बहुलो वैश्वानर इति, मुख्या आप उपदिशन् मुख्या मुखस्थं जलं मुख्या अप उपदिशन् द्वितीया अप उपदिशन्नुवाच एष वै रैः वैश्वानर इति। एवञ्च किं जातं, रयित्वविशिष्टः वैश्वानरः मुख्याः आपः एकैकं, सुतेजत्वविशिष्टः वैश्वानरः चक्षुषी। एवं तत्तद्गुणविशिष्टस्य वैश्वानरस्य इतः आरभ्य एतावत्पर्यन्तेषु भागेषु चिन्तनीयत्वेन उपदेशः तत्रैव वर्तते इति। तर्हि कथञ्चित् हृदये परमात्मा अस्ति इति कृत्वा इत्यादिकमपि नापेक्षते। हृदयपरिमाणमादाय चिन्तनम् अत्र न विवक्षितं। मूर्धादिषु चुबुकपर्यन्तेषु स्थानेषु उपासनार्थमस्य सम्पत्तिं प्रदर्श्य प्रादेशमात्रः इति वदति। इदानीं किमर्थं चिन्ता क्रियते इति वदति, तदेव इदमेव अयमेव प्रादेशमात्रपरिमाणः। परमात्मा कथम् उपासनार्थं चिन्तनीयम् उपदिष्टं खलु इदानीं, तदेव चुबुकमित्यधरं मुखफलकमुच्यते। अस्तु, चुबुकं नाम किमिति वर्णितं तावदेव। यद्यपि वाजसनेयके द्यौरधिष्ठात्वगुणाः समाम्नायते, आदित्यश्च सुतेजस्त्वगुणः, छान्दोग्ये पुनर्द्यौः द्यौः सुतेजस्त्वगुणः समाम्नायते, आदित्यश्च विश्वरूपत्वगुणः, तथापि नैतावता विशेषेण किञ्चित् धीयते प्रादेशमात्रश्रुतेरविशेषः। तत्र चिन्तनीयगुणानां किञ्चित् वैलक्षण्यमस्ति छान्दोग्ये बृहदारण्यके च। अस्तु, तदस्तु, मया तदर्थम् इदं न उदाहृतम्। एवं तावत्पर्यन्तं चिन्तनं क्रियते खलु, चिन्तनीयत्वेन उपदेशस्तु वर्तते खलु, तावत् अस्माकं निर्णयस्तु भवति। तथापि नैतावता विशेषेण वैलक्षण्येन इति किञ्चित् धीयते प्रादेशमात्रत्वश्रुतेरविशेषात्। प्रादेशमात्रत्वश्रुतिः तत्रापि अस्ति, अत्रापि अस्ति। सर्वशाखाप्रत्ययत्वाच्च इति। सर्वशाखाप्रत्ययत्वं नाम शाखाभेदेन आम्नातमपि समानं चेत् तत्रत्य विशेषः अत्र स्वीकर्तुं शक्यते। सम्पत्तिनिमित्तां प्रादेशमात्रश्रुतिं युक्ततरां जैमिनिराचार्यो मन्यते। तस्मात् यद्यपि इदमपि युक्तम्, पक्षः अभिव्यक्तेः हेतुना इदं प्रादेशमात्रत्वश्रुतिः योजनीया, अनुस्मृतेर्हेतुना योजनीया इत्यपि पक्षः युक्तः।
इदञ्च युक्ततरम् इति जैमिनिराचार्यो मन्यते। जैमिनिर्यद् मन्यते मम अपि इष्टमेव इति इदानीं सम्मत्यर्थं जैमिनिः अत्र आनीतः। जैमिनिराचार्यो मन्यते इत्युक्ते अहं तथा न मन्ये इति न, जैमिनिर्यद् मन्यते ममापि सम्मतम् इत्येव अत्र। इदं अतिष्ठा इति अस्ति अत्र, अतिष्ठा इति अस्ति, पश्यतु। अतिष्ठा इति वा किमपि कोऽपि अर्थः कल्पनीयः अस्ति भोः। अत्र स होवाच मूर्धानमुपदिशन्नुवाच एष वा अतिष्ठा वैश्वानर इति, एषा अतिष्ठा वैश्वानर इति। अतिष्ठा इति प्रतिष्ठा, प्रतिष्ठात्वगुणवान् वैश्वानरः अयम् इति उपदिशन्नुवाच इति। तत्र किमपि तत्र तात्पर्यं नास्ति। अस्तु समापयामि भो, इदं समापनीयमिति कृत्वैव एतावत् दूरं पठितम्। श्वः स्थापयितुं न शक्यते, इदं जातं तावदेव। आमनन्ति चैनमस्मिन्, अन्तिमं सूत्रम्। आमनन्ति चैनं परमेश्वरम् अस्मिन् चुबुकान्तराळे जाबालाः। मूर्धानमारभ्य चुबुकपर्यन्ते अन्तराळभागे अत्र जाबालाः अपि आमनन्ति। उपनिषदि जाबालोपनिषद्यपि एवमेव कल्पनं कृत्वा उपासनं विहितमस्ति। य एषो अनन्तः अव्यक्तः आत्मा सः अविमुक्ते प्रतिष्ठित इति प्रतिज्ञा। एवं प्रतिज्ञां कृत्वा य एषः अनन्तः अव्यक्तः आत्मा सः अविमुक्ते प्रतिष्ठित इति। अविमुक्ते इत्यस्य अर्थः ज्ञायते वा? अविमुक्तः वाराणसी क्षेत्रं, अविमुक्तः ईश्वरः कदापि तस्मात् न तत् क्षेत्रं न त्यजति इत्यर्थे अविमुक्तक्षेत्रम् इति उच्यते। अविमुक्ते प्रतिष्ठित इति तस्य क्षेत्रस्य माहात्म्यम् उपनिषद्यपि उक्तम्। अविमुक्ते प्रतिष्ठित इति। सः अविमुक्तः कस्मिन् प्रतिष्ठित इति। अविमुक्तः कुत्र प्रतिष्ठितः? सः देशः तद् वाराणसीक्षेत्रम् अविमुक्तक्षेत्रं, काशीक्षेत्रं। प्रथमतः अनन्तः परमात्मा अव्यक्तः परमात्मा कुत्र प्रतिष्ठितः? अविमुक्तक्षेत्रे प्रतिष्ठितः, काशीक्षेत्रे प्रतिष्ठितः। तत्क्षेत्रं कुत्र प्रतिष्ठितम् इति अग्रे अविमुक्तः कस्मिन् प्रतिष्ठित इति। वारणायां नास्याञ्च मध्ये प्रतिष्ठित इति। वरणायां नास्याञ्च मध्ये प्रतिष्ठित इति उपनिषत्। का वै वरणा का च नासीति, का वरणा का नासीति का इति पृष्ट्वा तत्र च एनामेव नासिकां इमामेव नासिकां वरणां नासीति निरुच्य। वरणा इति भ्रूः उच्यते, वरणा नाम भ्रूः। भ्रुवः नासिकायाश्च मध्ये, अत्र भ्रुवोर्मध्ये नासिकायाश्च मध्ये अत्र प्रतिष्ठितः इति भ्रूमध्यस्थं प्रदर्श्य दर्शयति। नासिकां वरणां नासीति निरुच्य या सर्वाणि इन्द्रियकृतानि पापानि वारयति सा वारणा। तत्र एवं कल्पनं कृत्वा अर्थवादं वदति। सर्वाणि इन्द्रियकृतानि पापानि वारयति इति सा वारणा। अतः वारणा इत्युच्यते भ्रूः। भ्रूः किमर्थं वारणा इत्युच्यते? इन्द्रियकृतानि पापानि वारयति इति वारणा। सर्वाणि इन्द्रियकृतानि पापानि नाशयति इति नासी। का च वारणा का च नासी इति पृष्ट्वा एवम् उपनिषदि कथनम् इति वर्तते। पुनरामनन्ति कथमश्च अस्य स्थानं भवति? भ्रुवोर्घ्राणस्य च यः सन्धिः स एष द्विलोकस्य परस्य च सन्धिः भवति। पश्यन्तु, भ्रुवोः घ्राणस्य च मध्ये यः सन्धिः, सन्धिभागः यः वर्तते सः द्विलोकस्य परस्य नाम ब्रह्मलोकस्य मध्ये विद्यमानः भागः सः इत्येवं माहात्म्यं दर्शयति। द्विलोकस्य ब्रह्मलोकस्य च सन्धानकर्तृ सन्धायकः सः इत्येवं सन्धिः भवति। तस्माद् एवम् इदं किमर्थमुक्तं प्रकृते इत्युक्ते समानरीत्या इदम् अन्यदुपासनम् अन्यः सन्दर्भः। तथापि इतः आरभ्य एतावत्पर्यन्तभागे
परमस्य परमात्मनश्चिन्तनोपदेशः अन्यत्रापि वर्तते इति केवलं प्रदर्शनमात्रम्। आमनन्ति च एनं परमेश्वरम् अत्र मूर्धानमारभ्य एतन्मध्यभागे परमेश्वरम् आमनन्ति अन्यत्रापि शाखायाम् इति जाबालोपनिषद् उदाहृता तावदेव। तत्सर्वं किञ्चित् उपोद्बलकयुक्तित्वेन इदमत्यन्तम् अप्रसिद्धं न इति एतत् प्रदर्शनाय उच्यते तावदेव। तस्माद् उपपन्ना परमेश्वरे प्रादेशमात्रश्रुतिः चिन्तनाय, इदमपि चिन्तनाय खलु उपदिष्टं। तथा कथम् इति न, तथा चिन्तनीयमिति उच्यते खलु उपासनार्थम्। एवं चिन्तनीयं। भ्रूः नाम किमर्थम् इत्युक्ते एवमस्ति, सर्वाणि पापानि नाशयति इत्यादि चिन्तनमर्थम् उपदेशः। तथाविधः परमेश्वरः अत्र उपास्यः इत्यभिप्रायेण। तस्माद् उपपन्ना परमेश्वरे प्रादेशमात्रश्रुतिः अभिविमानश्रुतिः। अभिविमानश्रुतिः कथं योजनीया? अभिविमानमात्मानम् इति पदं वर्तते। अभिविमानमात्मानम् अभिमानविषयः इत्यस्ति, तत् कथं योजनीयम् इति उच्यते। अभिविमानश्रुतिः प्रत्यगात्मत्व अभिप्राया प्रत्यगात्मतया सर्वैः प्राणिभिः अभिविमीयते इत्यभिविमानः परमात्मा। परमात्मा प्रत्यगात्मा एव। अयं परमात्मा वस्तुगत्या परमात्मा एव कार्यकरण उपाधिप्रविष्टः सन् जीवात्मत्वेन अस्माभिः अभिमन्यमानः अस्ति। अस्माकम् अभिमानस्य भ्रान्तेर्विषयः अस्ति। परमेश्वर एव जीवात्मत्वेन भ्रान्तिविषयः अस्माकम् अस्ति इति कृत्वा अभिविमानः इति श्रुतिः योज्यताम्। अतः अभिविमानः परमात्मा एव। अभिविमानमात्मानम् इति आरम्भे अस्ति। अभिविमानमात्मानम् इत्यस्ति, पश्यतु। अभिविमीयते अभिविमीते वा इदानीम् अभिविमीयते इति अभिविमानः। इदानीम् अभिविमीते कर्तृत्वं कर्तरि आदाय योजनं क्रियते। अभिविमीते वा सर्वं जगत्कारणत्वात् इति अभिविमानः। सर्वं अभिविमीते इति अभिविमानः। अभिविमीते प्रमिमीते प्रमिमीते इत्यर्थः। सर्वं जानाति, सर्वज्ञ इत्यर्थः। अभिविमीते इति अभिविमानः सर्वजगत्कारणत्वात् इति वा योजनीयं। तस्मात् परमेश्वरो वैश्वानरः इति सिद्धम् इति द्वितीयः पादः। ओम शन्नो मित्रः।